हरि ओम सुप्रभातम। ओहो हो अहो भाग्यम। नमस्ते वेदान्तः। नमस्ते सायदे। स्वागतम्। आगच्छतु उपविशतु। धन्यवादः। सर्वं कुशलं वा? आम् सर्वं कुशलमस्ति। भवती एतत् पुस्तकं पश्यतु। कथम् अस्ति एतत् पुस्तकम्? एतत् संस्कृतस्य समीचीनं पुस्तकमस्ति। ओहो हो बहु शोभनम्। एतत् पुस्तकात् बहूनि वाक्यानि अस्ति। आम् एतत् पुस्तकम् अवश्य पठतु। अस्तु अनन्तरं पठामि। अस्तु अहं गच्छामि। तिष्ठतु। पानीयं स्वीकरोतु। क्षम्यतामस्तु। किञ्चित् स्वीकरोतु। अस्तु धन्यवादः। किञ्चित् शर्करा स्वीकरोतु। अस्तु ददातु। अतः अहं गच्छामि। नमस्कारः। नमस्कारः धन्यवादः। धन्यवादः।